लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम् विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम् मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम् अस्मत्कुलेश्वरं देवम् अस्मच्छत्रुनाशनम् अस्मदिष्टप्रदाधारं शास्तारं प्रणमाम्यहम् पाण्ड्येशवंशतिलकं केरळे केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम् पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धपठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे त्र्यम्बकपुराधीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्तारं प्रणमाम्यहम् शिववीर्यसमुद्भूतं श्रीनिवासदनूद्भवं शिखिवाहानुजं वन्दे शास्तारं प्रणमाम्यहम्।